एतच्छोमस्य सूर्यस्य सर्वलिङ्गकुष्ठावैति मानमन्त्रं पवित्रम् ॐ नमो भगवते रुद्रागामम्बों दक्षिणाङ्गरुद्राग नमः शुभं शान्तं जगन्नाथन्नोमानुग्रहकारणं शिवमेकम्बरं वन्दे शिकाराय नमो नमः ॐ भूर्भुवस्सुवः ॐ शिं अमैतमृत्यरमदन्नहागन्वैवस्वजानो अभयन्द्रनाथो नमस्ते नमाभनिश्चेतानो गयस्य जनान्नस्य देवतेः नमो भगवते रुद्रागाय शिवं पश्चिमाङ्गरुद्राय नमः वाहनं ॐ भूर्भुवस्सुवः ॐ वां वाहनं वृषभोगस्य वासुदेव कण्ठभूषणं वन्दे नमो नमः ॐ वां लक्ष्मीरुद्रोमा विशान्तरः नमो रुद्राय पुष्टाय वृक्षर्मे पाहे नमो भगवते रुद्राय उत्तराङ्गरुद्राय नमः यत्र गोत्रस्य गन्धर्वो सर्वं व्यापनमीश्वरो जलिङ्गं पूजयन् नित्यङ्गकाराय नमो नमः ॐ भूर्भुवस्सुवः ॐ यं रुद्रो अग्नयो अक्षयमूर्ति शिवो रुद्रो विश्वाभुवना विदेशतस्मै रुद्राय नमोऽस्तु ॐ नमो भगवते रुद्राय यं ॐ ऊर्ध्वाङ्गरुद्राय नमः तत्पुरुषाय विद्महे महादेवाय धीमहि रुद्रप्रचोदयात् वर्तागणरित्तलेत्तगणकप्रस्पर्धिने दोमयो धनुषापमेतजनकं ताम्राधनो सुन्दरो पिङ्गलजनाभारप्रवर्धोरगम् सिद्धसुरासुरेन्द्रपदं पूर्वस्वहं शूलिनः नमो भगवते रुद्राय नमो पूर्वमुखाय नमः दक्षिणेच्छरगण्ड घोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशरीरेभ्यो नमस्ते अश्वरुद्ररूपेभ्यः कालाप्रबलाङ्गलद्युजलभूम्यावर्तविन्द्येक्षणो करुणाद्भासनभोगमस्तगमणिप्रोक्येन नमस्कान्दुरमो कप्रोदकपालशुक्लसकलं व्याकेन सच्छेखरो वन्दे दक्षिणेश्वरस्य विलम्भूतङ्करमुग्रं मुखम् नमो भगवते रुद्राय मम ॐ दक्षिणमुखाय नमः सत्योजातं वदध्यानि सत्योजाताय वै नमो नमः भवेनाथभवे भवस्भवान् भवोद्भवाय नमः कालिकाजलमिन्द्रकुन्दशालङ्गोक्षेयमेन प्रभा हस्ताभ्यक्तवरन्दने श्रीपदेरभ्यर्जनं योगभिः పూజ అయినాడు వాడు వచ్చాను కానీ మర్చిపోయాను నేను ఆ కింద తీసాను ఇవి మర్చిపోయాను